श्रीशैलेशदयापात्रं धीभक्त्यादिगुणार्णवं यतीन्द्रप्रवणं वन्दे रम्यजामातरं मुनिं यो नित्यमच्युतपदाम्बुजयुग्मरुक्मव्यामोहतः तदितराणि तृणाय मेने अस्मद्गुरोः भगवतोऽस्य दयैकसिन्धोः रामानुजस्य चरणौ शरणं प्रपद्ये। तस्मै रामानुजार्याय नमः परमयोगिने श्रुतिस्मृतिसूत्राणाम् अन्तर्ज्वरमशीषमत्। श्रीवेङ्कटेशङ्करिशैलनाथं श्रीदेवराजं घटिकाद्रिसिंहं कृष्णेन साकं यतिराजमीडे स्वप्ने च दृष्टान् मम देशिकेन्द्रान्। यतीश्वरं प्रणम्याहं वेदान्तार्यं महागुरुं करोमि बालबोधार्थं यतीन्द्रमतदीपिकाम्। यतीन्द्रमतदीपिकायां प्रथमोऽवतारः। तत्र प्रत्यक्षभेदनिरूपणानन्तरं प्रत्यक्षादिना वस्तूनां ग्रहणप्रकारः, तदनु ग्रहणे च सम्बन्धः सन्निकर्षादयः, तद्विषये च सविशेषाद्वैतिनां सिद्धान्तनिरूपणम्। पूर्वं प्रत्यक्षं द्विविधं भवति, निर्विकल्पकं सविकल्पकम् इत्येवं रूपेण न्यरूपी। निर्विकल्पकम् इत्येतत् प्रकाररहितम् इति तु नाङ्गीक्रियते। प्रकाररहितस्य वस्तुनः एव जगतीतले अभावात्। जगति प्रकाररहितमेव नास्ति चेत् तद्ग्रहणं भवति चेत्, तज्जानाति चेत्, तत् अवगच्छति चेदपि तेन सहैव खलु अवगच्छेत्, जानीयात्। अतः सर्वं ज्ञानं सविकल्पकमेव। निर्विकल्पकम् इति व्यवहारः प्रथमपिण्डग्रहणविषये भवति। यतोहि प्रथमपिण्डग्रहणे अधिकानाम् अपेक्षितानां प्रकाराणां ग्रहणं न भवति, अपितु अल्परूपेण न्यूनरूपेणैव तत्रत्यानां विशेषणानां ग्रहणं भवति। कदाचित् किञ्चित् कश्चित् इति गृह्णाति, कदाचित् पुरुषः इति गृह्णाति, कदाचित् शिखी पुरुषः इति ग्रहणं भवति, कदाचित् तज्जातीयः अयं पुरुषः इत्यपि ग्रहणं भवति। परन्तु प्रथमपिण्डग्रहणे ग्रहणं तु प्रकारसहितस्यैव भवति। कदाचित् केषाञ्चिदेव विशेषणानां ग्रहणं भवेत्, एकस्यैव वा भवेत्, एकस्यापि कदाचित् किञ्चित्त्वेन वा भवेत्, परन्तु विशेषणसहितमेव प्रथमपिण्डग्रहणमपि। द्वितीयादिपिण्डग्रहणेषु सप्रत्यवमर्शं तद्गतं संस्थानादिकं गुणादिकं जात्यादिकं, संस्थानं नाम जातिः, संस्थानादिकं गुणादिकं
अन्यान्यधर्मादीनाञ्च ग्रहणं करोति। अतः सविकल्पकं वा भवेत् निर्विकल्पकं वा भवेत् उभयमपि सप्रकारकमेव ज्ञानम्। तत्र कारणं किमिति चेत् ग्रहण अनुगुणम् एव खलु ज्ञानं भवति। विशेषणरहितस्य ग्रहणमेव न भवति, यतोहि विशेषणरहितं न उपलभ्यते। विशेषणरहितस्य ग्रहणमेव न भवति, यतोहि विशेषणरहितं वस्तु एव नास्ति। अतः वक्ति ज्ञानस्य अनुपलम्भात् अनुपपत्तेश्च इति। तर्हि ग्रहणं कथं भवति वस्तुनः पदार्थस्य इति चेत् तद्विषये नैयायिकानामेव सरणिः। आत्मनि ज्ञानं जायते जीवात्मनि, अतः अयं जीवः ज्ञानगुणकः अपि। यद्यपि जीवात्मा ज्ञानस्वरूपः ज्ञानघनः, ज्ञानस्वरूपे जीवात्मनि घटपटादिविषयकं ज्ञानं जायते। नैयायिकाः ज्ञानरूपगुणवान् आत्मा इति वदन्ति। ज्ञानरूपगुणवान् आत्मा इति चेत् आत्मा ज्ञानवान्, परन्तु ज्ञानं तस्य स्वरूपं न। घटपटादिसदृशः एव अयम् आत्मापि, पाषाणसदृशः, तत्र ज्ञानं जायते इति। वयं तु आत्मा चेतनः, चैतन्यविशिष्टः। चैतन्यं तस्य स्वरूपं। चेतनस्य अस्य आत्मनः यद् ज्ञानं स्वरूपं, यतोहि स्वप्रकाशः। ज्ञानस्वरूपे ज्ञानस्वरूपे आत्मनि घटपटादिविषयकं ज्ञानं जायते। अतः ज्ञानगुणकः अपि इति अङ्गीक्रियते। अतः आत्मनि ज्ञानं जायते। कथं जायते? बहिर्विद्यमानस्य वस्तुजातस्य ज्ञानं कथं जायते इति चेत् तद्वक्ति। आत्मा मनसा संयुज्यते, मनः इन्द्रियेण, इन्द्रियम् अर्थेन। आत्मा अंतरिन्द्रियं मनः प्रेरयति। प्रेरणानुसारं मनः बहिरिन्द्रियं चक्षुषं प्रेरयति, चक्षुः प्रेरयति। किमिति? त्वं गच्छ तद्गृहाण इति। अतः आत्मा यदा इच्छति तदानीं मनः प्रेरयति, मनः इन्द्रियं प्रेरयति, इन्द्रियं वस्तु प्राप्नोति, पदार्थं प्राप्नोति। नाम चक्षुरिन्द्रियस्य किरणाः इन्द्रियमेव स्वयं सूक्ष्मरूपेण विद्यमानः घटादिकं प्राप्नोति, ततः घटप्रत्यक्षो भवति। अतः इन्द्रियाण्येव गत्वा विषयग्रहणं कुर्वन्ति। पाकालये विद्यमानस्य कस्यापि रुचिकरस्य पदार्थस्य रसोभूयिष्ठस्य
घ्राणेनैव ग्रहणं घ्राणेन्द्रियं तावत्पर्यन्तं गच्छति मध्ये वायुना अपि सह आनीतो भवति ग्रहणं करोति नाम विषयः यत्र वर्तते तत्र गत्वा इदं प्राप्नोति रसोभुविष्टं वस्तु जिह्वायाः उपरि आनयामः चेत् तत्र विद्यमानं रसं प्राप्य रसनेन्द्रियं रसस्य ग्रहणं करोति इदं मधुरम् इति शब्दोत्पत्ति देशः तत्र उत्पद्यते शब्दः अतः कर्णेन्द्रियमत्र अस्ति इंद्रियं शब्दं प्राप्य तस्मादपि शब्दः वायुनापि आनीतः अपि भवति आनीयमानं तं शब्दं एतत् कर्णकुहरं ग्रहणं करोति शब्दः आयाति वीचीतरङ्गन्यायेन कदम्बमुकुलन्यायेन च समायाति शब्दात् शब्दान्तरमुत्पाद्य पूर्वतनशब्दः नष्टो भवति आगतः शब्दः कर्णकुहरपर्यन्तमायाति कर्णकुहरे प्रविष्टस्य तस्य शब्दस्य ग्रहणं तदेव श्रोत्रेन्द्रियं गृह्णाति अत्र सर्वत्रापि तादृशी स्पष्टता नास्ति परन्तु रूपग्रहणं भवति खलु चक्षुषा ग्रहणं भवति तत्र चक्षुरिन्द्रियमेव स्वीयैः किरणैः तत्र प्राप्य तद्गतं रूपं गृह्णाति अतः इन्द्रियाणां प्राप्य प्रकाशः तदेव वक्ति इन्द्रियाणां प्राप्य प्रकाशकारित्वात् प्रकाशकारित्वम् इन्द्रियेषु अस्ति इन्द्रियं विषयं प्राप्य प्रकाशं कारयति तत् मनोद्वारा पुनः आत्मनि अनुभूतिम् उत्पादयति इदं रूपम् इदं मधुरम् अयं सुगन्धः योऽयं शब्दः भेरी निनादेन समुत्पन्नः इति ग्रहणं करोति इत्यर्थः अतः घटादिरूप अर्थस्य चक्षुरादीन्द्रियाणाम् इन्द्रियस्य च सन्निकर्षे सति अयं घटः अयं पटः इति चाक्षुषं ज्ञानं जायते घटादिरूपपदार्थाः घटः पटः कुड्यं कुसूलं किमपि पुस्तकम् उपनेत्रम् अर्थस्य इन्द्रियस्य च सम्बन्धः भवति चेदलं सन्निकर्षे सति इन्द्रियाणां वस्तुना सह सम्बन्धः सन्निकर्षशब्देन व्यवह्रियते हस्तयोगो संयोगः हस्तयोः सन्निकर्षः इति न अयं सम्बन्धः द्रव्ययोः सम्बन्धः इन्द्रियस्य विषयेण सह ग्रहणार्थं योऽयं सम्बन्धो भवति सः सम्बन्धः सन्निकर्षे शब्देन उच्यते एवं इन्द्रियस्य घटादिना सन्निकर्षे सति अयं घटः अयं पटः इदं कुड्यम् इदं पुस्तकम् इदम् उपनेत्रम् इति ज्ञानं जायते तज्ज्ञानं चाक्षुषज्ञानं यदा श्रोत्रेन्द्रियेण अयं भेरीनिनादः इति ज्ञानं जायते तज्ज्ञानं शाब्दज्ञानम् एवं स्पार्शनादयो प्रत्यक्षोऽपि
त्वगिन्द्रियस्य कठिनादिस्पर्शस्य च औष्ण्यशीतादिस्पर्शस्य च सन्निकर्षे सति अयमुष्णः इदं शीतम् इदं कठिनम् अयं मृदुः इत्यादि स्पर्शज्ञानमपि भवति इत्यर्थः। स्पर्शनप्रत्यक्षम् एवमेव घ्राणजप्रत्यक्षं रासनप्रत्यक्षं श्रौत्रप्रत्यक्षं शब्दसाक्षात्कार इति तत्र तत्रापि ग्राह्यम् इत्यर्थः। ज्ञेयम् स्पर्शनप्रत्यक्षज्ञानं घ्राणजप्रत्यक्षग्राह्य घ्राणं ज्ञानं श्रौत्रप्रत्यक्षज्ञानम् इत्यादिरूपेण तत् अवगन्तव्यम् इत्यर्थः। इन्द्रियस्य वस्तुनः योऽयं सन्निकर्षः वर्तते तत्कृते संयोगसन्निकर्षः इत्युच्यते। यतोहि चक्षुरिन्द्रियम् एवञ्च घटः पदार्थः सः पार्थिवः पदार्थः एषः तेजोद्रव्यम् यद्यपि उभयमपि पाञ्चभौतिकम् अधिकांशः तेजोद्रव्यस्य इति कृत्वा तत्र तेज इति व्यवहारः अन्यत्र च पृथिवी इति व्यवहारः। एवञ्च घट इन्द्रिययोः योऽयं सम्बन्धः सन्निकर्षः सः संयोगसन्निकर्षः इत्युच्यते। अस्तु घटस्य ग्रहणं संयोगसन्निकर्षेण भवति। घटे रूपमस्ति रूपस्यापि ग्रहणं भवति खलु। चक्षुरिन्द्रियं घटमपि गृह्णाति घटगतरूपमपि गृह्णाति पुस्तकमपि गृह्णाति पुस्तकगतरूपमपि गृह्णाति। तर्हि पुस्तकस्य ग्रहणे संयोगः सन्निकर्षः पुस्तकगतरूपस्य ग्रहणे संयुक्तसमवायः सन्निकर्षः पुस्तकगतरूपगतरूपत्वग्रहणे संयुक्तसमवेतसमवायः सन्निकर्षः इति खलु नैयायिकानां भणतिः। अतः तद्यन्नैयायिकाः उपपादयन्ति तद्वदेव अङ्गीक्रियते वा सिद्धान्ते इति आदौ एव एतादृशतत्त्वनिरूपणे संशयः उदीयात्। अतः वक्ति यथा निर्विकल्पकसविकल्पकविषये निर्विकल्पकं निष्प्रकारकमित्येवं रूपेण तेषाम् उपपादनं वर्तते। अतः प्रकारशून्यं किमपि नास्त्येव खलु तज्ज्ञानं कथं भवेत्। अतः निष्प्रकारकं ज्ञानं निर्विकल्पकम् इति वयं नाङ्गीकुर्मः निष्प्रकारकस्यैव अभावात्। अतः सर्वं सविशेषविषयग्रहणमेव निर्विशेषवस्तुनः एव अभावादिति यथा पूर्वं प्रोक्तं तद्वत् अत्रापि संयोगः सन्निकर्षः संयुक्तसमवायः सन्निकर्षः संयुक्तसमवेतसमवायः सन्निकर्षः क्रमेण घटगतरूपगतरूपगतरूपगतरूपत्वस्य ग्रहणे भवति इत्युक्तमासीत् खलु। अतः वक्ति
अत्र संयोगः सन्निकर्षः तेन सन्निकर्षेण घटस्य ग्रहणं भवति रूपस्य ग्रहणम् इति चेत् तदानीं संयुक्ताश्रयणं सन्निकर्षः यतोहि समवायरूपः अतिरिक्तः कश्चन पदार्थः अस्माभिः नाभ्युपगतः वेदान्तिभिः अतः संयुक्तसमवायेन रूपस्य ग्रहणं संयुक्तसमवेतसमवायेन रूपत्वस्य ग्रहणं न युज्यते अतः संयोगसम्बन्धेन घटस्य ग्रहणं संयुक्ताश्रयेण सम्बन्धेन रूपस्य ग्रहणं रूपत्वस्य ग्रहणमपि संयुक्ताश्रयेण सम्बन्धेनैव संयुक्ताश्रिताश्रयसम्बन्धः इत्याद्यपि वक्तव्यस्य आवश्यकता नास्ति अन्यथा रूपं रूपगतं रूपत्वं रूपगतरूपत्वगतरूपत्वत्वम् इति तद्गतधर्माः ये वर्तन्ते तद्विषयेऽपि अनवस्थाप्रसङ्गः तेषां ग्रहणप्रक्रियायामपि संयुक्तसमवेतसमवाय सन्निकर्षेण संयुक्तसमवेतसमवेतसमवाय सन्निकर्षेण इत्यादिना उपपादनीयम् आपतति तत् गौरवाय एवं तु भवितुमेव नार्हति बुद्धेः अपि एका सीमा भवति ततोप्यग्रे बुद्धिः ग्रहणमपि कर्तुं न पारयति यथा एकम् इत्येवं रूपेण विद्यमानायाः संख्यायाः अनन्तरं कियद्वा शून्यं स्थापयितुं शक्नुमः परन्तु कियत् शून्यं स्थापयामः चेत् वयं शब्दैः अभिगमपुरस्सरम् अभिधानपुरस्सरम् अवगच्छामः तत्र संशयो भवति अतः अवगमनम् अधिकादधिकम् अयुतम् अर्बुदं तावत्पर्यन्तं भवेत् ततोप्यग्रेपि बिलियन् ट्रिलियन् इत्युक्तं चेदपि अग्रे शब्दैः उपपाद्य बोधं न प्राप्तुं शक्नुवन्ति अतः 2 ट्रिलियन् 4 ट्रिलियन् 5 ट्रिलियन् 100 ट्रिलियन् इत्येवं रूपेणैव वदन्ति अतः अत्रापि एवमेव संयोगः सन्निकर्षः संयुक्ताश्रयणं सन्निकर्षः ततोप्यग्रे उक्त्वा किमर्थं तत्कृते बुद्धौ गौरवः शब्देऽपि गौरवः ग्रन्थेऽपि गौरवः वयं तु अनपेक्षितरूपेण यद्यद् ईषदिव विलक्षणवत् गृह्यते तत्सर्वमपि पृथक् पृथक् इति उपपादयन्तो न भवामः अतः समवायः इति नाङ्गीक्रियते अतिरिक्तः पदार्थः अतः संयुक्तसमवायः इत्यादि संशये सन्निकर्षादयः न भवितुमर्हन्ति अतः लाघवमार्गः कः इति चेत् संयोगः सन्निकर्षः संयुक्ताश्रयणं सन्निकर्षः संयुक्ताश्रयणत्वरूपेण सन्निकर्षेण ग्रहणं तु सर्वत्रापि समानम् तदेव उक्तं द्रव्यग्रहणे संयोगः सम्बन्धः द्रव्यगतरूपादिग्रहणे समवाय अनङ्गीकारात् संयुक्ताश्रयणं सम्बन्धः कोऽयं सम्बन्धः इति चेत् संयुक्ताश्रयणं
तत्रापि अग्रे प्रत्यक्षस्य द्वैविध्यम् अर्वाचीन अनर्वाचीनरूपेणापि उपपादयति। अर्वाचीनम् आस्माकीनम् एतत्कालीनम् इत्यर्थः। अनर्वाचीनम् अर्वाचीनं न अर्वाचीनम् अनर्वाचीनं नाम प्राक्तनम् इत्यर्थः। अर्वाचीनम् आस्माकीनम् इति चेत् इन्द्रियेण प्राप्यमानं प्रत्यक्षं चाक्षुषं प्रत्यक्षं येन इन्द्रियेण प्राप्यते तादृशं प्रत्यक्षम्। इन्द्रिय अनपेक्षम् इन्द्रियस्य अपेक्षां विनापि प्रत्यक्षं भवति योगिनां सिद्धपुरुषाणां। सिद्धपुरुषाः अत्रैव उपविश्य देशान्तरे यस्य कस्यापि किं भवति तदपि अत्र उपपादयन्ति। ध्यानमग्नाः भूत्वा अवगन्तुं पारयन्ति। यद्यपि तत्र योगिनां प्रत्यक्षे इन्द्रियाणाम् अपेक्षा सर्वथा न भवति, तथापि प्रत्यक्षत्वं तु अस्ति। यतोहि प्रत्यक्षमेव तद् ज्ञानं तेषां कृते। अत एव तत् प्रत्यक्षं योगिप्रत्यक्षम् इत्येवं रूपेण उपपाद्यते। कश्चन योगविशेषः, सम्बन्धविशेषः, सिद्धिविशेषः तेन तत् प्राप्नुवन्ति। इन्द्रिय अनपेक्षं यद्वर्तते तदपि पुनः स्वयं सिद्धं दिव्यम् इत्यपि भवति योगिनां कृतेपि। इन्द्रिय अनपेक्षं यद्भवति स्वयं सिद्धं दिव्यम् इति स्वयं सिद्ध्यति। तेषां कृते तेषां योगबलेन सिद्ध्यति। इन्द्रियस्य अपेक्षा तत्र नास्ति। तत् स्वयं सिद्धं। द्वितीयं दिव्यं। दिव्यं नाम भगवत्प्रसादजन्यम् इत्यर्थः। अर्वाचीनम् अनर्वाचीनम् इत्युक्तं खलु। तत्र अनर्वाचीनम् इन्द्रिय अनपेक्षम्। इन्द्रियापेक्षया न भवति। यत् नित्यमुक्तानां वर्तते, ईश्वरस्य च अस्ति। इन्द्रिय अनपेक्षं यत् योगजन्यं दिव्यञ्च तत्। अतः तत् अर्वाचीनम् अनर्वाचीनम् इति मुक्तानां खलु। तत् किमर्थमुक्तं? मुक्तानां स्वरूपमत्र न भवति खलु, अग्रे अस्ति खलु चेत् अग्रे उपपाद्यते। परन्तु अत्र प्रसङ्गात् अनर्वाचीनविभागविषये अपि किञ्चित् उक्तम्। अन्यथा तु एतत् सर्वं तु अर्वाचीनमेव। अतः एवं साक्षात्कारिप्रमाकरणं प्रत्यक्षम् इति प्रत्यक्षलक्षणं प्रतिपाद्य तत्र यथावस्थितव्यवहारानुगुणज्ञानत्वं लक्षणं प्रोक्तं, तत्र दलप्रयोजनमपि दर्शयति। यथावस्थितव्यवहारानुगुणत्वे सति ज्ञानत्वं। ज्ञानत्वमात्रम् उच्यते चेत् अनुवित्यादिषु अतिव्याप्तिः। अतः यथावस्थितव्यवहारानुगुणत्वम् इति वदति। यथावस्थितव्यवहारानुगुणज्ञानत्वं स्मृतावपि अस्ति।
स्मृतिरपि ज्ञानं तद् यथावस्थितव्यवहारानुगुणमेव भवति, यथा वर्तते तथैव स्मरति, व्यवहारानुगुणमेव स्मरति। अतः यथावस्थितव्यवहारानुगुणत्वे सति प्रमात्वस्य स्मृतावपि सत्वात् स्मृतौ एव अस्य लक्षणस्य अतिव्याप्तिः। प्रत्यक्षं प्रमाणं, स्मृतिः प्रमाणमिति न, स्मृतिः पृथक् प्रमाणं न इत्यर्थः। अतः स्मृतेः अपि गणनायां स्मृतौ यथावस्थितव्यवहारानुगुणज्ञानत्वं यद्यपि अस्तीव भाति, अतः स्मृतिमपि एकं प्रमाणरूपेण उपादाय प्रमाणानि चत्वारि इत्युपपादयन्तु इत्याक्षेपे सति स्मृतेः प्रामाण्यम् अङ्गीकर्तुं शक्यते, परन्तु स्मृतौ संस्कारस्य अपेक्षा वर्तते, स्मृतिः प्रत्यक्षमूला च वर्तते। अतः प्रत्यक्षमूलत्वात् प्रत्यक्ष एव अन्तर्भावः, पृथक् प्रमाणरूपेण न। स्मृतिः प्रमाणन्नेति न वदामः, परन्तु स्मृतिः अतिरिक्तं प्रमाणं न इत्येव अभिप्रायः। यतोहि स्मृतावपि यथावस्थितव्यवहारानुगुणत्वम् अस्ति, यथावस्थितव्यवहारानुगुणमेव स्मरणं भवति चेत् तदानीमेव तत् स्मरणं प्रमाणं भवति। तादृशमेव स्मरणं वयमपि वाञ्छामः व्यवहारादिषु। अतः तत् स्पष्टयति, स्मृतेः प्रामाण्य अङ्गीकारेपि अङ्गीक्रियते, संस्कार अपेक्षा वर्तते स्मृतेः, तद्विना स्मृतिर्न भवति। संस्कारमात्रजन्यं ज्ञानं स्मृतिः इत्युक्तेः प्रत्यक्षमूलत्वात् स्मृतेः स्मृतिः प्रत्यक्षाधारेणैव भवति। यदि मया प्रत्यक्षेण आलोकितं तस्यैव अहमत्र स्मर्तुं शक्नोमि, अनालोकितस्य स्मरणं न भवति। अतः प्रत्यक्षमूलत्वात् प्रत्यक्षे एव अन्तर्भावः इति स्मृतेः पृथक् प्रमाणत्वं नाङ्गीक्रियते। अतः प्रमाणानि त्रीण्येव, न चतुर्थः अपि कश्चन एकः अतिरिक्तः इति तात्पर्यम्। एवं स्मृतेः स्वरूपं लक्षणादिकम् उपपाद्य अग्रे साक्षात् स्मृतेः एव निरूपणं क्रमप्राप्तस्य करोति। का नाम स्मृतिः, तत् कथं भवति इत्यादिकं तु निरूपयिष्यति। तत् अनन्तरं पश्यामः।